श्रीमहालक्ष्मीस्तोत्रम्। नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः। कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नाढ्यायै नमो नमः। सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः। सस्याधिष्ठात्रिदेव्यै च सस्यलक्ष्म्यै नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना च सम्भास्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी स्तनन्धयानां त्वं माता शिशूनां शैशवे तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः त्यक्तस्तनो मातृहीनः स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि पुत्रान् मह्यं च देहि मे कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं सर्वाधिकारमेवं वै प्रभावां च प्रतापकं जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा तु महेन्द्रश्च सर्वैः सुरगणैः सह ननाम साश्रुनेत्रोऽयं मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददौ लक्ष्मी सन्तुष्टासुरसंसदि ययुर्दैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययौ हरेः क्रोडं हृष्टां क्षीरोदशायिनः ययतुस्तौ स्वस्वगृहं
ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् द्राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नाढ्यायै नमो नमः सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः सस्याधिष्ठात्रिदेव्यै च सस्यलक्ष्म्यै नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना च सम्भास्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी स्तनन्धयानां त्वं माता शिशूनां शैशवे तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः त्यक्तस्तनो मातृहीनः स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि पुत्रान् मह्यं च देहि मे कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं सर्वाधिकारमेवं वै प्रभावां च प्रतापकं जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा तु महेन्द्रश्च सर्वैः सुरगणैः सह ननाम साश्रुनेत्रोऽयं
मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददौ लक्ष्मी सन्तुष्टासुरसंसदि ययुर्दैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययौ हरेः क्रोडं हृष्टां क्षीरोदशायिनः ययतुस्तौ स्वस्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् द्राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नाढ्यायै नमो नमः सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः सस्याधिष्ठात्रिदेव्यै च सस्यलक्ष्म्यै नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना च सम्भास्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी स्तनन्धयानां त्वं माता शिशूनां शैशवे तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः त्यक्तस्तनो मातृहीनः स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि
बलं देहि सुरेश्वरी, कीर्तिं देहि धनं देहि, पुत्रान् मह्यं च देहि मे, कामं देहि मतिं देहि, भोगान् देहि हरिप्रिये, ज्ञानं देहि च धर्मं च, सर्वसौभाग्यमीप्सितं, सर्वाधिकारमेवं वै प्रभावां च प्रतापकं, जयं पराक्रमं युद्धे परमैश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रश्च सर्वैः सुरगणैः सह ननाम साश्रुनेत्रोऽयं मूर्ध्ना चैव पुनः पुनः, ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः, सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः, देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां, केशवाय ददौ लक्ष्मी सन्तुष्टासुरसंसदि, ययुर्दैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद, देवी ययौ हरेः क्रोडं हृष्टां क्षीरोदशायिनः, ययतुस्तौ स्वस्वगृहं ब्रह्मेशानौ च नारद, दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम्, इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः, कुबेरतुल्यः स भवेत् द्राजराजेश्वरो महान्, सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः, पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां, सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः, महासुखी च राजेन्द्रो भविष्यति न संशयः। नमः कमलवासिन्यै नारायण्यै नमो नमः, कृष्णप्रियायै सारायै पद्मायै च नमो नमः, पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः, पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः, सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः, सुखदायै मोक्षदायै सिद्धिदायै नमो नमः, हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः, कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः, कृष्णशोभास्वरूपायै रत्नाढ्यायै नमो नमः, सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः, सस्याधिष्ठात्रिदेव्यै च सस्यलक्ष्म्यै नमो नमः, नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः, वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे, स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये, गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता, सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी, अदितिर्देवमाता त्वं कमला कमलालये, स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता, त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा, शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा, क्रोधहिंसावर्जिता च वरदा च शुभानना, परमार्थप्रदा त्वं च हरिदास्यप्रदा परा, यया विना जगत्सर्वं भस्मीभूतमसारकं, जीवन्मृतं च विश्वं च शवतुल्यं यया विना, सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी, यया विना च सम्भास्यो बान्धवैर्बान्धवः सदा, त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः, धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी, स्तनन्धयानां त्वं माता शिशूनां शैशवे तथा त्वं सर्वदा माता
सर्वेषां सर्वविश्वतः त्यक्तस्तनो मातृहीनः स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि पुत्रान् मह्यं च देहि मे कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं सर्वाधिकारमेवं वै प्रभावां च प्रतापकं जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा तु महेन्द्रश्च सर्वैः सुरगणैः सह ननाम साश्रुनेत्रोऽयं मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददौ लक्ष्मी सन्तुष्टासुरसंसदि ययुर्दैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययौ हरेः क्रोडं हृष्टां क्षीरोदशायिनः ययतुस्तौ स्वस्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् द्राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रिणां सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नाढ्यायै नमो नमः सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः सस्याधिष्ठात्रिदेव्यै च सस्यलक्ष्म्यै नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा
यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना च सम्भास्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी स्तनन्धयानां त्वं माता शिशूनां शैशवे तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः त्यक्तस्तनो मातृहीनः स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि पुत्रान् मह्यं च देहि मे कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं सर्वाधिकारमेवं वै प्रभावां च प्रतापकं जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा तु महेन्द्रश्च सर्वैः सुरगणैः सह ननाम साश्रुनेत्रोऽयं मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददौ लक्ष्मी सन्तुष्टासुरसंसदि ययुर्दैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययौ हरेः क्रोडं हृष्टां क्षीरोदशायिनः ययतुस्तौ स्वस्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् द्राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। इति श्रीब्रह्मवैवर्ते महापुराणे द्वितीये प्रकृतिखण्डे नारदनारायणसंवादे महेन्द्रकृतं श्रीमहालक्ष्मीस्तोत्रं सम्पूर्णम्।